বিদ্যা চ্যানেলে আপনাকে স্বাগতম। ওম হরি ওম তৎ সৎ, ওম হরি ওম তৎ সৎ, ওম হরি ওম তৎ সৎ, ওম নমো ভগবতে বাসুদেবায়, ওম নমো ভগবতে বাসুদেবায়, ওম নমো ভগবতে বাসুদেবায়। শ্রীমদ্ ভগবদ্ গীতা ধ্যানম। ওম পার্থায় পতিবুদ্ধিতা ভগবতা নারায়ণং স্বয়ং ব্যাসেন গদিতানং পুরাণমুনিনা मध्ये महाभारतम् अद्वैतमृतवर्षिणीं भगवतीमष्टादशाध्यायीम् अम्बोतं सुबोधयामि भगवद्गीते भगवद्दर्शिनीं। नमोऽस्तु ते व्यासविशालबुद्धे कुलारविन्दाय तपतरनेत्र श्रीमातया भारततैलपूर्णा प्रज्वलित ज्ञानमय प्रदीप प्रपन्ना पारिजाताय तैत्रवक्त्राय कान्नाय ज्ञानमुद्राय कृष्णाय गीतामृते दुहे नमः। सर्वोपनिषद्गावो दुग्धगोपालनन्दन भारतवर्ष सुधीर्भोक्ता दुग्धं गीतामृतं महत् वसुदेवं सुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। भीष्मद्रोणतटजयदजलं गान्धारनीलोत्पलं शल्यग्राहो प्रतिदीपेन भवनीकर्णेन वेलाकुला अश्वत्थामा विकर्ण गुरुमकरा दुर्योधनापतिः सौतीर्णा खलु पाण्डवे नानाख्यानं केशवं हरिकथा सौदिना उदितं लोके सज्जन शकपदैर्हरहो पेयमानं मुदा द्वार भारत पङ्कजं कलिमलापसंसीनाश्रयोऽसे मुखं करोति वाचालं प्रपङ्गं लङ्घयते गिरिं यते कृपातमहं वन्दे परमानन्दमाधवम्। यं ब्रह्मा वरुणेन्द्ररुद्रमुरतिस्तुतन्ति देवैः जय साङ्गप्रदगमौपसयन्ति गायन्ति यं सामगा ध्यानावस्थगतेन मनसा पश्यन्ति यं गेन यस्सन्तानं न विदुसुरासुरगणदेवै तस्मै नमः। ॐ नमो भगवते वासुदेवाय। श्रीमद्भगवद्गीता प्रथमाध्याय अर्जुन विषाद युग धृतराष्ट्रयुवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सव मामका पाण्डवस्यैव श्रीमद्भगवत सञ्जय सञ्जय उवाच दृष्टात् पाण्डवानीकं पुरं दुर्योधनस्तथा आचार्य उपसङ्गम राजा व्रजन भ्रमित पश्येतान् पाण्डुपुत्रान् महर्षाज महितं च पुरं द्रुपदपुत्रेण तव शिष्येन धीमता अत्र सुरा महेशसा भीमार्जुना समायुधि युधान विराटश्च द्रुपदश्च महारथ दिशकेतु किस्तान काशीराजश्च वीर्यवान् पुरोजित कुन्तीभुजश्च शैवश्च नरपुङ्गवः सुरामनन्तश्च विक्रामन्त उत्तमौजश्च वीर्यवान् सौभद्रदेवपदयश्च सर्वे एव महारथा। अस्माकं तु विशिष्टये तन्निबोध द्विजोत्तमं नायका मम सन्नास संक्रान्तान ब्रवीमिते ब्रवाण भीष्मश्च कर्णश्च कृपश्च समितिञ्जय अश्वत्थामा विकर्णश्च सौमदत्ति जयदत्त अन्ये च बहवः सुरा मदर्थे त्यक्त जीविता नानाशस्त्रपहारणा सर्वे युद्ध विशारदा अपरजस्तं तदस्माकं बलं भीष्माभिलिखितं परजत्तं तदमीदे स्म बलं भीमाभिलिखितम् अयनेषु च सर्वेषु यथा भागमवस्थिता भीष्ममेव विरकन्तु भवन्तः सर्व एव हि तस्य समजहेमं हर्षं गुरुविद् पितामह सिंहनादं विदुश्चैव सङ्कटदत्तो पदाभवान् ततः सङ्गाश्च भेषज पणबाणगोमुखा सहस्रेव हवन्त तु सशब्दो महाभवत् ततः सत्ये हैरुक्ते महति शरण्ये स्थित माधव पाण्डवश्चैव दिवसङ्गपदं दत्तो पाञ्चजह्नं ऋषिकेशं देवदत्तं धनञ्जय पण्डवदन्तो महासङ्गं भीमकर्मा विगदर अनन्त विजयं राजा कुन्तीपुत्र युधिष्ठिर नकुलसह देवश्च सुकुसमणि पुष्पक काश्यश्च परमेशाश्च शिखण्डीश्च महारथ विश्वधर्म विराटश्च सात्विकीश्च पराजित द्रुपदो द्रुपदेयाश्च सर्वस्य पृथिवीपते सुभद्र महाबाहु शङ्करधनु पृथक् पृथक् सघोष रात्रराष्ट्रायण हृदरायणि बादराय नवश्च पृथिवीं चैव तुमुलहवन्नुदाय अत्र व्यवस्थितान दृष्टा तत्र कवितज प्रवीते शस्त्र सम्पादे धनुरुद्धम पाण्डवः ऋषिकेश तदा वाग्मिदमाह मयि कृते अर्जुन उवाच सेनारय व्योमते स्तपं रतं स्थापय मेहच्युत ययवान तेनानिवेदेहं युद्धकामानवस्थिता कर्मीयासः युद्धमस्तिनानधर्मसमागता राष्ट्रराष्ट्रयुद्धे प्रियोचिकित्सः सञ्जय उवाच एवमुक्ता ऋषिकेश गुराकेशेन भारत सेनारयो व्योमध्ये स्थापयिता रथोत्तमं भीष्मद्रोण प्रमुखः सर्वेषां च महीकृता उवाच पार्थ पश्येतान् समवेतान् कुरुनिति तत्रापश्चात् स्थितान् पात्र पितॄनत्र पितामह आचार्यजन्मातुलान् पात्रान् पुत्रान् पौत्रान् सगिनिस्तथा ससुरान् सहोदरयश्चैव सेनरयो पुरयोऽपि तान् समीक्ष्य सकुन्तेय सर्वान् बन्धुव्यवस्थिता कृपया परमया विश्व विशदग्नि महाब्रवीत् अर्जुन उवाच दृश्यमान संजानन् कृष्णं स्म समवस्थितान् सीदन्ति मम गात्राणि मुखं च परिशुष्यति देवतुश्च शरीरमे रोमहर्षश्च जायते गाण्डीवं सहस्रस्ते हस्तात्तक चैव परिदहते न च शुक्लमव्यवस्थितं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विमितानि केशव न च सेनरेव पश्यामि हन्ता सजनमाहवे न काङ्के विजयं कृष्ण न च राज्यं सुखानि च किं न राज्यं गोविन्दं किं भुगे जीवितेन वा जसामर्थे काङ्गितनं न राज्यं भोगा सुखानि च त्वयिमेव स्थिता युद्धे पणादश्चादनानि च आचार्यपितरा पुत्रश्चैव च पितामह मातुलपुत्रपुत्रा सेना समन्दिनस्तथा यथा नहं तु इच्छामि कृतनह्यपि मधुसूदन कोऽपि तिलकराजस्य हतो किं नो मयि कृते निहत तत्र राष्ट्र न काङ्पीति जनार्दन पापमेव श्रेयस्माद् होते तान तायिन सर्वानन्ता वयं हन्तं धातराष्ट्र सबान्धवान् स्वजनं हि कथं हन्ता सुखिन सेव माधव वैधवेत न पश्यामि लोभः पतो वेचते स कुलकयं कृतं दृशं मित्रद्वेष पापकम्। कतमनो गेवस्वामि पापदवस्वामि भवरतितं कुलकयं स्थितमदोषमुपवसन्ति जनार्दनं कुलकये पुनसन्ति कुलधर्मा सनातना धर्मेण से कुलमकृत सधर्मोऽपि भवतु अधर्माभि भवत कृष्ण वसुदन्ति कुलस्त्रिय त्रिषु दशासु बान्धेव जायते वर्ण शङ्कर शङ्कर संहायैव कुलग्लानं कुलस्य च सन्ति लुप्तदण्डकजपगृह दोषैरैते कुलग्लानं वर्ण शङ्कर कारके उत्सदन्ते जातिधर्म कुलधर्मश्च शाश्वता उत्सन्न कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वास भवति दस्मृग्मः अतः महत् पापं कर्तुमेव सीताभयं यदराज्य सुकुलभेन हन्तुं सज्जनमुद्रिता यदि मापतिकार शस्त्रं शस्त्रपायन दासराष्ट्रा हने हन्नु हन्ते किमतरं भवेद। सञ्जय उवाच एवमुक्ता अर्जुन सङ्केत उपस्थोपाविशत् विसिद्ध संहरणं चापं सुख संविघ्नमानस इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां शास्त्रे श्रीकृष्ण।